फणिफणार्पितं ते पदाम्बुजं तृणकुचेश्वना कृन्दिरिच्छयं स्वाहा। मधुरया गिरा बल्गुवाक्यया बुधमनोज्ञया पुष्करेक्षणा दिदिकरीरिमा वीरमुह्यते रदरसेधुना प्याययशुना स्वाहा। तव कथामृतं तप्तजीवनं कविभिरीडितं कल्मषापहं श्रवणमङ्गलं श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जना स्वाहा। प्रहसितं प्रिया प्रेमवीक्षणं विरहणं च ते ध्यानमङ्गलम् राशिसंविदो याहि स्पृशा वकनो मना शोभयन्ति स्वाहा। चलति यद्व्रजा चारयन् पशो नलिन सुन्दरं नाथ ते पदं शिलतृणाङ्कुरे सीदति तिना कलिलतां मना कान्त गच्छति स्वाहा। दिन परीक्षये नीलकुन्तले वनरुहाननं बिभ्रदावृतं घनरजस्वलं दर्शयन् मुहुर्मनसि न स्मरं वीरयच्छसे स्वाहा। प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं सन्तमं च ते रमणदस्तने स्वपर्याधियं स्वाहा। सुरतवर्धनं शोकनाशनं सुरितवेणुना सुष्ठुचुम्बितं इतररागविस्मारणं नृणां वितरवीरनास्ते धरामृतं स्वाहा। अटति यद्भवान् अहन्निकाननं त्रुटियुगायते त्वां पश्यतां कुटिलकुन्तलं श्रीमुखं च ते जडमुदीक्षतां पक्षकृद्दिशां स्वाहा। पतिसुतान्वया भ्रातृबान्धवान् नतिविलङ्घ्यते त्यच्युता गता गतिविदस्तवो गीतमोहिता कितवयोषितां कस्ते जिन्यसे स्वाहा। राशिसंविदं।